जटाधरं पाण्डुरङ्गम् शूलहस्तं कृपानिध्य सर्वरोगहरन् जगदुत्पत्तिकर्ते च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरादया कर्पोरकान्तिहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नस्वदीर्घकृशस्तूल पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय यदन च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते ्रह्म हरे मध्ये अङ्गे देवः सुदाशिवः मूर्तित्रय स्वरूपाय दत्तात्रेय नमोऽस्तु भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोतितपरब्रह्माय दत्तात्रेय नमोऽस्तु जम्बुद्रीपि भिक्षाटनं गृहे ग्रामे हेममयं हेममयङ्करे नानास्वादमयी भिक्षा दत्तात्रेय नमोऽस्तु ब्रह्मज्ञान द्रा वस्त्रे चाकाश भूतले चाकाशभूतले बोधाय दत्तात्रेय नमोऽस्तु ते अवधूत सत्यरूप सदाचार सत्यधर्मपरायण सत्याश्रय परोक्षाय दत्तात्रेय नमोऽस्तु पे वनमाला यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोस्तु ते क्षराक्षरस्वरूपाय परात्परातराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते दत्त लक्ष्मीश दत्त स्वात्मस्वरूपिणी गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं इदं स्तोत्रम् इदं स्तोत्रं प्रत्यक्षकारकम् दत्तात्रेय प्रसादाच्च नारदेन प्रकीर्तितम् इति श्रीनारदपुराणे नारदविरचितं नारद श्रीदत्तात्रेयस्तोत्रम्